माधवाय नमः गोविन्दाय नमोऽस्तु स्तंभ रक्षार्या माळी बे हात जोडी नमस्कार करी राखवाना ओम दत्क्षुक्रदेव हे दांबो रस्तात् शुक्रम उचरत जये मासरदः सतन जीवय सतम् प्रभाम शरदः सतमदीनाः श्याम शरदः सतम् भूयश्च शरदः गणेशं स्मरणम् हस्ते पुष्पाञ्जलिं गृहीत्वा अरि ओमा नमो गणेभ्यो भिओ गणा नमो नमो ब्रादे भिओ ब्रादा नमो नमो ग्रसे भिओ ग्रसा नमो नमो दिरोबे भिओ विश्वारुपे विष्टबो नमः गणा बदे महाद्यायामी ध्यानार्दे सकलो बजारार्दे गंधाक्षत बुझवानिम समरबलामी नमस्करोमी औरणि पूजनम् महस्ते वुष्पांजल गृहीत्वा अरणिं ध्यायेत सर्वदेवी मरणीरूपधारिणी ध्यायामि शमि यज्ञकार्यप्रवन्विति यज्ञ भूर्भोष्व अरण्यै नमस्करोमि गन्धं त्यारण्यति तिलक करावजो शास्त्रीजी एनी उपर पुष्प मुकावजो अने त्या मानसोप चार पूजन ये अरणीनु ओम अगनेर जानिद्रामा जिप्रेखानाउ स्त उर्बस्यस्या युरसि पूरूरवा असि गायत्रेणत्वा जंदसा मंधामि द्रिष्टु भेनत्वा जंदसा मंधामि जागतेनत्वा

ॐ भूर्भुवः स्वः उर्वशीगुरूरवाभ्यां नमः अरण्यै नमः धूपमाघ्राभयामि दीपं दर्शयामि नैवेद्यं निवेदयामि नैवेद्यमुक्युज गुरुजी द्या हा जमाडियापूद्या ॐ अरण्ये नमः प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा उमाय स्वाहा परम परमात्मने नमः मध्ये जलं समरपयामि जलमादायो अनेन यथाशक्ति पूजनेन इष्टपूर्त साधन भूताभ्याम अग्नियो निरूपाभ्य मुरवसे वूरवोभ्या मदुरुत्राणिभ्यां अरण्येई એટલે કે લાકડા થી લાકડું ઘસી આપણી ભાષામાં સમજવું હોય તો અને એનાથી જે અગ્નિ ઉત્પન્ન થાય એ અગ્નિ આપણે આ નવે નવ કુંડ ની અંદર પધરાવીશું પાવો શ્રી મેલડી જય મંગલમ મહેશભાઈ કડી તેમજ દીપકભાઈ તથા પ્રવીણભાઈ આ મહાનુભાવોનું જય માળી પરિવાર સ્વાગત કરે છે હાર્દિક સ્વાગત છે પધારો અને માતાજીની અસીમ કૃપા મળે એવા મંગલમ મહેશભાઈ કડી તથા દીપકભાઈ તથા પ્રવીણભાઈ જેમનું હાર્દિક સ્વાગત કરે છે ॐ मगनेन्दूतम् पुरो दधे हविह देवा मो बबरुवे आसा दयादिहातन्नः समनसौष चे दशाभरे हि ोष्ठतवेदसौ शिवो भवदमदीयानाः मास्त्वाग्न ऋ वो वर्तयन्धो संवत्सरा ऋयो जाने सतेआ सान्दिव्ये नादीदीहिरो चने नब्श्ववा ना आभाहि प्रदीपस चतरा संजयद्य सवाग्ने प्रचबोधयैनमुच्च तिष्ठमहरे सौभगाय मा चरिघधुमसता ते अगणे ब्रह्माणस्ते जशसः सन्धु मान्ये वामगणे प्रेणदे ब्रह्मणा मे शिवो अग्नेश भावना सपतना नो अभीताजिंच स्वे गए जागृण्यपयुन्न इग्ने पुरी धार यार ई म निघ्रान्मोर्वजितो निकारिणः क्षतरमगणे श्रूयामस्तुभ्यमुपसत्ता तु वृद्धान्ते क्षत्रेणाग्ने स्वायोः सको र मित्रे नाग्रे मित्र दे हे स्वाहा सजाताना मद्यामस्ता ए आदिने हो अदि स्त्री दोत्य मगने मत्यरा धीमगने दोरीता साहसवासा स्म शुभब्जो सहवीरा दृघ्यो जा तेद अ निषदेरा गण क्षत्रृत्ति दीह विशा

प्रवदियै मानोजायोः प्रभदयै रामप्राणां प्रवदि यै रक्षोः शरोत्राम्रवदयै अग्निनारायण नारायण नारायण हरे हरे I'm on. अटर्त्यज्ञा शेरी तेरी सब से नारे नारे हरे हरे નારાયણ જય જય હો સુંદર અગ્નિ અરણી મંથન દ્વારા અગ્નિનારાયણ ભગવાન નું પ્રાગટ્ય થઈ ચૂક્યું છે એ અગ્નિનારાયણ ભગવાન સમૃદ્ધ બને ચાલો દરેક યજમાનો પોતાની જગ્યાએ બિરાજમાન થઈ જાય બેસી જાવ બેસી જાઓ અને હાથ ની અંદર પુષ્પ ને જોખા રાખો અને આવો આપણા ચંદ્રયાગ કર્મની અંદર ભગવાન અગ્નિ નારાયણ પધાર્યા છે અગ્નિ નારાયણ નું સ્વાગત કરીએ ઓમ

भूर्भुवस्व पिंगलनामाग्नये नमः ध्यायामि चिंतयामि ये पुष्प ने जो खा तुम्हारी आगर जी कुंड से इन्हीं ऊपर अर्पण करी आपो पिंगल नाम अग्नये नमः नमस्करोमि चलो एक भूदेव त्याग दक्षिण दो ब्रह्मासनम दरिक जमानो बे हाथ जोड़ी वंदन करे राघो ओम दक्षिण दो ब्रह्मासनम उत्तरद प्रणिता यावत् कर्म समाप्ति सवत तम ब्रह्मा भव ब्रह्मानुगुनातम तिष्ठन समिदोभ्याधाय सपवित्र हस्तेन ईशानुगुणदारभ्य ईशानुगुण पर्युक्षणम् मनसा स्वाहा इदं इन्द्राय स्वाहा इदमिन्द्राय नग्नय स्वाहा सोमाय स्वाहा इदं सोमाय न दरे यजमानो हाथनि अष्प चोखा राखो अग्निनारायण ब्रह्माजिने वन्दन करो अग्निं प्रज्वलितं वन्दे जातवेदो हुतासन सुवर्ण वर्णमल सित्ता विशवत मुख यथा चतुर्मुखो ब्रह्मा स्वर्गलोके पितामह